श्रियै भूयात् श्रीमच्चरवणभवत्वं शिवसुतः प्रियप्राप्त्यै भूयाः प्रतनगजवक्त्रस्य सहज त्वयि प्रमोद्रेकात् प्रकटवचसा स्तोतु मनसा मया रब्धं स्तोतुं तदिदमनुमन्यस्व भगवन् राजच्चरदुतितराकाहिमकर ब्रूढज्योत्स्नाभास्मितवदनषट्कस्त्रिनयनः पुरःप्रादुर्भूय स्फुरतु करुणा पूर्णहृदयः करोतु स्वात्यं वै कमलदलबिन्दूपमहृदि न लोकेन्यं देवं न तजनकृतप्रत्ययविधिं विलोके भीतानां निखिलभयभीतैकशरणं कलौ कालेऽभ्यन्तर्हरसि तिमिरं भास्कर इव प्रलुब्धानां भोगेष्वपि निखिलभोगान् वितरसि शिवस्वामिन् देव श्रितकलुषनिक्षेषण गुरो भवद्वान्दध्वंसेमिकिरशतकोटिप्रतिभट शिवप्राप्त्यै सम्यक् फलितसदुभाय प्रकटन ध्रुवं त्वत्कारुण्ये कलिरपि कृति भूतविभवः असक्तानां कर्मस्वपि निखिल निःश्रेषय कृतौ पशुत्वग्रस्तानां पतिरसि विपासत्वकलने प्रशस्तानां भूम्नां निधिरसि निरोधा निजसुषां सक्तानां कर्ता जगति धृतशक्ति किल भवान् रुषार्तानां हर्ता विषयी विषयाणां घटयिता तृषार्तानां काले परममृतवर्षी घन इव प्रजाज्ञानार्तानां निखिल विचिकित्सा परिहरो विषग्रस्तानां त्वं सकलभयहर्ता विलससि रसादिज्ञं भक्तैरधिगमधिकं वर्धय विभो प्रसीद त्वं भूय प्रकटय चितानन्दलहरीम् असारी संसारे सदसति नमलिप्तं मम मनः कुसीदं भूयान्मे कुशलवति निःश्रेयसपते महामोहारण्ये विचरति मनस्तन्नियमयन् न हन्तां निःशेषीकुरु करुणया त्वं स्नपय माम् महीयो माहात्म्यं तव मननमार्गे स्फुरतु मे महस्तोमाकारे त्वयि मतिजुषीत्यात्क्वनुतमः वलक्षाभं स्निग्धं वदनकमलेभ्यः प्रसृमरं मिलत्कारुण्यार्द्रं मृतितभुवनार्तिस्मितमिदं पुलिन्दापत्यस्य प्रकटपुलकोद्रेकजनकं दलद्दैन्यं खेदं हरतु सततं नक्षुरगुरो अतीतो ब्रह्मादीन् कृतिमुखकृतकारणपतीन् क्षितिस्तोयं वह्निर्मरुदसी वियतत्वमखिलं पतिकृत्यानां त्वं परिणतचिदात्मेक्षणवतां धृतिस्त्वं द्यातत्सन् दिशसि निजसायुज्य पदवीं त्वात्मा त्वच्चित्तस्त्वदनुभव बुद्धिस्मृतिपतः त्वया व्याप्तं सर्वं जगदिदमशेषं स्थिरचरं
सदा योगी साक्षात् भजति तव सारूप्यममलम् त्वदायत्तानां किं न हि सुलभमष्टौ च विभवाः कति ब्रह्माणो वा कति कमलनेत्रा कति हराः कति ब्रह्माण्डानां कति च शतकोटिष्वधिकृताः हृताज्ञासन्तस्ते विविधकृतिरक्षा हृदिकराः अतः सर्वैश्वर्यं तव यदपरिच्छेद्य विभवम् नमस्ते स्कन्दाय त्रिदशरि परिपालाय महते नमः क्रौञ्जाभिज्ञासुरदलनतक्षाय भवते मक्सूरक्रूरधृतसरिपुण्डाध्वरकृते नमो भूयो भूयो नतिकृतवदने जागरवते शिवस्त्वं शक्तिस्त्वं तदुभयतमख्यं पृथगसिस्तवे ध्याने पूजा जभनियमुख्येष्वभिरताः भुवि स्थित्वा भोगान् सुशिरमुपभुज्य प्रमुदिताः भवन्ति स्थाने तत्तदनु पुनरावृत्तिविमुखाः गुरोर्विद्यां लब्ध्वा सकलभयहन्त्रीं च पपराः पुरश्चर्यामुख्यक्रमविधिजुषोध्याननिपुणाः व्रतस्तैकामौघैरभिलषितवाञ्छां प्रियभुजाः चिरं जीवन्मुक्ता जगति विजयन्ते सुकृतिनः सरज्योत्स्ना शुभ्रं स्फटिकनिकुरुम्बाभरुचिरं स्फुरन्मुक्ताहारं धवलवसनं भावयति यः प्ररोहत्कारुण्यां ऋतबगुलधाराभिरभिदः चिरं सिक्कात्मा वै स भवति च विच्छिन्ननिगडः वृथा कर्तुं दुष्टान् विविधविषवेगान् समयितुं सुधारोचिष्कोटे प्रतिभटरुचिं भावयति यः अधः कर्तुं साक्षात् भवति विनता सुनमचिरात् विदत्ते सर्पाणां विविधविधदर्पापहरणम् प्रवालाभापूरे प्रसरति महस्ते जगदिदं दिवं भूमिं काष्ठात् सकलमपि सञ्चिन्तयति यः द्रवीकुर्यात् चेतस्त्रिदशनिवहानामपि सुखाद् भुवि स्त्रीणां पुंसां वसयति तिरच्चामपि मनः नवाम्बोधश्यामं मरकदमणिप्रज्ञमतवा भवन्तं ध्यायेद्यो भवति निपुणो मोहनविदौ दिविष्टानां भूमावपि विविधेषु वसदां नृणां देवानां वा वियति चरतां पत्रिपणिनां कुमारश्रीमं स्वां कनकसदृशापं स्मरति यः समारब्धस्तम्भे सकलजगतां वा प्रभवति समस्तद्युक्तानां प्रबलपृतनानां सवयसां ब्रह्मत्तौयाग्राणां किडिहयगजानां च सबदी चटात्कारैत्साहं सहकृतमहाधूमपटल पुटाकारं साक्षात् स्मरति यदि मन्त्री सकृदभिः हठादुच्चाटाय प्रभवति मृगाणां सपततां
पटुर्विद्वेषे स्याद्विधिरचितपासं विघटयन् स्मरन् घोराकारं तिमिरनिर्कुम्भस्य सदृशं जपन्मन्त्रान् मध्यः सकलरिबुधर्पक्षपयिता सरुद्रेणौपम्यं भजति परमात्मन् गुहविभो वरिष्ठः साधूनामपि च नितरां त्वद्भजनवान् महाभूतव्याप्तं कलयति च यो ध्याननिपुणः स भूतैः सन्त्यक्तस्त्रिजगति च योगेन सरसः गुगस्वामिन्नन्तर्दहरयति यस्त्वां तु कलयन् जगन्मायो जीवन् भवति स विमुक्तः पटुमतिः शिवस्वामिन् गौरी प्रियसुतमयूरासनगुहे चमून् युक्त्वा नामान् अखिलदुरितौगान् शपयति इहासौ लोके तु प्रबलविभवः सन् सुविचरन् विमानारूढोऽन्ते तव भजति लोकं निरुपमम् तव श्रीमन्मूर्तिं कलयितुमनिसोऽहमधुना भवत्पादाम्बोजं भवभयहरं नौमि चरणम् अतः सद्याद्रीश प्रमथगणनाथात्मज विभो गुहस्वामिन् दीने वितनुमयुकारुण्यमणिसम् भवायानन्दाब्धे श्रुतिनिकरमूलार्तमखिलं निगृह्य व्याहर्तुं कमलजमसक्तं तु सहसा ब्रुवाणस्त्वं स्वामिक्षितिधरपते देशिकगुरो गुगस्वामिन् दीने मयि वितनुकारुण्यमणिसम् अगस्त्यप्रष्टानाममलहृदयाब्जैकनिलयं सकृद्वा नद्यातं पदकमलयुग्मं तव मया तथापि श्रीजन्ती तलनिलयदेवेश वरद गुगस्वामिन् दीने मयि वितनुकारुण्यमणिसम् रणे हत्वा शक्त्या सकलधनुजां तारकमुखान् हरिप्रज्ञेन्द्राणामपि सुरमुनीनां भुविरुणां मुदं कुर्वाणाः श्रीशिवशिखरिनाथत्वमखिलां गुहस्वामिन् दीने मयि वितनुकारुण्यमणिसम् शरद्राघाजै वातृकविमलषड्वक्त्रविलसद् द्विषड्बाघो शक्त्या विदलितमहाक्रौञ्चशिखरिन् हृदावास श्रीहल्लहगिरिपते सर्वविदुषां गुगस्वामिन् दीने मयि वितनुकारुण्यमणिसम् महान्तं केहीन्द्रं वरद सहसारुह्य दिविषद्गणानां सर्वेषामभयतमुनीनां च भजतां वलाराते कन्या रमण बहुपुण्याचलपते गुगस्वामिन् दीने मयि वितनुकारुण्यमणिसम् महद्ब्रह्मानन्दं परशिवगुरुं सन्ततलसत् तटित्कोटिप्रज्ञं सकलदुरितादिग्ममलम् हरिप्रज्ञेन्द्रामरगणनमस्कार्य चरणं गुहं श्रीसङ्गीतप्रिय महमन्तर्हृदि भजे।